लते वा पादपे लग्ना कामं त्वच्छरणं गता बाहुभ्यां सम्परिष्वज्य निवसामे शुचिस्मृता। यम उवाच अन्यं त्रयस्व सोऽसृणि देवीं देव्यस्ते क्षणे यस्तु ते काममोहेन चेतसा विभ्रमं गतः तस्य देवस्य देवेत्वं भवेत्थावरवर्णिनि एप्सितां सर्वभूतानां वर्याशंसन्ति मानवाः सुभद्रां चारु सर्वाङ्गीं संस्कृतां परिचक्षते तत्कृतेऽपि सुविद्वांसो न करिष्यन्ति तोषणं परितापं महाप्राज्ञे न करिष्ये दृढव्रतः चित्तं मे निर्मलं भद्रे विष्णुरुद्रे च संस्थितम् अतः पापं न नेच्छामि धर्मचित्तो दृढव्रतः। व्यास उवाच असकृत् प्रोच्यमानोऽपि तया चैवं दृढव्रतः कृतवान् यमः कार्यं तेन देवत्वमाप्तवान् नराणां दृढचित्तानाम् एवं पापं अकुर्वताम् अनन्तं फलमित्याहो तेषां स्वर्गफलं भवेत्। एतत्तु यम्युपाख्यानं पूर्ववृत्तं सनातनं सर्वपापहरं पुण्यं श्रोतव्यमनसूयया यश्चेतत् पठते नित्यं हव्यकव्येषु ब्रह्मणः संतृप्ता पितरस्तस्य न विशन्ति यमालयम् यश्चेतत् पठते नित्यं पितॄणामनृणो भवेत् वैवस्वतेभ्यतेऽप्याभ्यो यातनाभ्यः प्रमुच्यते। पुत्रे तदाख्यानमनुत्तमं यमया तवोदितं वेद पदार्थनिश्चितं पुरातनं पापहरं सदा नृणां किमन्यदध्येव वदामि शंसा। इति श्रीनरसिंहपुराणे यमीयमसंवादो नाम 12 अध्यायः। अथ 13 पतिव्रता की शक्ति, उसके साथ एक ब्रह्मचारी का संवाद, माता की रक्षा परम धर्म है, इसका उपदेश। श्री शुक उवाच विचित्रेयं कथा तात वेदकी मे त्वयेरिता अन्या पुण्याश्च मे ब्रूहि कथा पाप प्रणोषिणी। व्यास उवाच अहं ते कथयिष्यामि पुरा वृत्तमनुत्तमं पतिव्रताय संवाद कस्यचित् ब्रह्मचारिणः कश्यपो नेतिमान् नाम ब्रह्मणो वेदपारगः सर्वशास्त्रार्थतत्त्वज्ञो व्याख्याने परिनिष्ठितः स्वधर्मकार्यनिरत परधर्मपराङ्मुखः ऋतुकालाभिगामे च अग्निहोत्रपरायणः सायं प्रातर्महाभाग हुत्वाग्निं तर्पयन् द्विजान् अतिथीनागतान् गेहं नरसिंहं च पूजयत् तस्य पत्नीं महाभागा सावित्री नामतः पतिव्रता महाभागा पत्युः प्रियहिते रता भर्तुः शुश्रूषणेनैव दीर्घकालमनिन्दिता परोक्षज्ञानमापन्ना कल्याणी गुणसम्मता तया सह सधर्मात्मा मध्यदेशे महामतिः नन्दिग्रामे वसन्धीमान् स्वानुष्ठानपरायणः अथ कौशलिको विप्रो यज्ञशर्मा महामतिः तस्य भार्या भवत्साध्वी रोहिणी नामतः सर्वलक्षणसम्पन्ना पते शुश्रूषणे रता सा प्रसूता सुतं त्वेकं तस्मात् भर्तुरनिन्दिता सा यावरवृत्तिस्तु पुत्रे जाते विचक्षणः जातकर्म तदा चक्रे स्नात्वा पुत्रस्य मन्त्रतः 12 हनितस्यैव देवशर्मेति बुद्धिमान् पुण्याहं वाच हित्वा तु नाम चक्रे यथा विधिः उपनिष्क्रमणं चैव 4थे मासि यत्नतः तथा न प्राशनं 6ठे मासि चक्रे यथा विधिः संवत्सरे ततः पूर्णे चूर्णाकर्म च धर्मवित् कृत्वा गर्भाष्टमे वर्षे मृतबन्धं चकार सा सोपनीतो तथा न्यायं पित्रा वेदमधीतवान् स्वीकृते त्वेकवेदे तु पिता स्वर्लोकमस्थितः मात्रा सहास दुःखे सा पितर्युपरते सुतः
धैर्यमास्थाय मेधावे साधुभिः प्रेरितः पुनः प्रेतकार्याणि कृत्वा तु देवशर्मा गतस्तुतः गङ्गादिषु तीर्थेषु स्नानं कृत्वा यथा विधिः तमेव प्राप्तवान् ग्रामं यत्रास्ते सा पतिव्रता सम्प्राप्य विश्रुता सोऽथ ब्रह्मचारे महामते भिक्षाटनं तु कृत्वा से जपन् वेदमतन्द्रितः कुर्वन्नेवाग्निकार्यं तु नन्दिग्रामे च तस्थिवान् मृते भर्तरिवन्माता पुत्रे प्रव्रजिते तु सा दुःखमनुप्राप्ता नियतं रक्षकं विना अथ स्नात्वा तु नद्यां वै ब्रह्मचारे स्वर्कपटं छितो प्रासाद्यशोक्षार्थं जपन्नासीत् वाग्यतः काको बलाका तद्वस्त्रं परिगृह्यासु जग्मतुः त्रौ दृष्ट्वा भर्त्सयामास देवशर्मा ततो द्विजः विष्ठामुत्सृज्य वस्त्रे तु जगमुस्तस्य भर्त्सनात् रोषेण वीक्षयामास खेयान्तो पक्षिणौ तु सः तद्रोषवह्निना दग्धो भूम्यां निपतितौ खगौ स दृष्ट्वा तौ क्षितिं यातौ पक्षिणो विरम्य गतः तपसा न मया कश्चित् सदृशोऽस्ते महीतले इति मत्वा गते भिक्षाम् अटितुं ग्राममञ्जसा अटन् ब्राह्मणगेहेषु ब्रह्मचारे तपस्मये प्रविष्टस्तद्गुह्यं वत्स गृहे यत्र पतिव्रता तं दृष्ट्वा याच्यमानापि तेन भिक्षां पतिव्रता वाग्यता पूर्वं विज्ञाय भर्तो कृत्वानुशासनं चालयामास तत्पादौ भूया उष्णेन वारिणा आश्वास्य स्वपतिं सा तु भिक्षां दातुं प्रचक्रमे तथा क्रोधेन रक्ताक्षो ब्रह्मचारे पतिव्रतां दग्धो कामस्तपो वीर्यात् पुनः पुनरुदक्षतः सावित्री तु निरीक्षेवं हसन्ति सा तमब्रवीत् न काको न बलाकाहं क्रोधेन तु यौमृत न देतेरद्य कोपात्मन् भिक्षां मत्तो यदिच्छसि तयैव मुक्ता सावित्र्या भिक्षामादाय सौग्रतः चिन्तयन् मनसा तस्य शक्तिं दूरार्थवेदिनीम् एत्याश्रमे मठे स्थाप्य भिक्षापात्रं प्रयत्नतः पतिव्रतायां भुक्तायां गृहस्थे निर्गते ययौ पुनरागम्य तद्गेहं तामुवाच पतिव्रतां ब्रह्मचार्योवाच प्रब्रूह्येतन् महाभागे पृच्छतो मे यथार्थतः विप्रकृष्टार्थविज्ञानं कथमाशु तवाभवत् इत्युक्ता तेन सा साध्वी सावित्री तु पतिव्रता तं ब्रह्मचारिणं प्राह पृच्छन्तं गृहमित्यवे शृणुस्वावहितो ब्रह्मन् यन्मां त्वं परिपृच्छसि तत्तेऽहं सम्प्रवक्ष्यामि स्वधर्म परबृंहितं स्त्रीणां तु पतिशुश्रूषा धर्म एषा परिस्थितः तमेवाहं सदा कुर्यां नान्यमस्मै महामते दिवारात्रमसन्दिग्धं श्रद्धया परितोषणं कुर्वन्त्या मम सम्भूतं विप्रकृष्टार्थदर्शनम् अन्यच्च ते प्रवक्ष्यामि निबोध्वत्वं यथेच्छसि पिता यायावर शुद्ध तस्माद्वेदमदित्यवे मृते पितरि कृत्वा तु प्रेतकार्यं मिहागतः उत्सृज्य मातरं द्रष्टुं वृद्धां दीनां तपस्विनीं अनाथां विधवामत्र नित्यं सोदरपोषकः यया गर्भे धृता पूर्वं पालितो लालितस्तथा तां त्यक्त्वा विपिने धर्मं चरन् विप्रं न लज्जसे यया तव कृतं ब्रह्मन् बाल्ये मलनिक्रन्तनं दुःखितां तां गृहे त्यक्त्वा किं भवेद्विपिने ततः मातृदुःखेन ते वक्त्रं पूतिगन्धमिदं भवेत् पित्रेव संस्कृतो यस्मात् तस्मात् शक्तिरभूदियम् पक्षे दग्धा सुदुर्बुद्धे पापात्मनं साम्प्रतं वृथा वृथा स्नानं वृथा तीर्थ वृथा जप्तं वृथा हुतं सजैवति वृथा ब्रह्मन् यस्य माता सुदुःखिता यो रक्षे सुतं भक्त्या मातरं मातृवत्सलः तस्तेहानुष्ठितं सर्वं फलं चामुत्र चेहहे मातुश्च वचनं ब्रह्मन्
पालितं व्यर्नरोत्तमे ते मान्यास्ते नमस्कार्य इह लोके परत्र च अतस्त्वं तत्र गत्वाद्य यत्र माता व्यवस्थिता तां त्वं रक्षय जीवन्तीं तद्रक्षाते परं तपः क्रोधं पारित्यजेज्जैनं दृष्ट्वा दृष्टविघातकं तयो कुरुवधे शुद्धिं पक्षिणोरात्मशुद्धये यथा तथ्येन कथितम् एतत् सर्वं मया तव ब्रह्मचारिण कुरुष्व त्वं यदिच्छसि सतां गतिम् इत्युक्त्वा विररामाथ द्विजपुत्रं पतिव्रता स्वपितामह भूयोऽपि सावित्रीं तु क्षमापयन् अज्ञानात् कृतपापस्य क्षमस्व वरवर्णिनि मया तवाहितं यच्च कृतं क्रोधनिरीक्षणं तच्छमस्व महाभागे हितमुक्तं पतिव्रते तत्र गत्वा मया यानि कर्माणि तु शुभव्रते कार्याणि तानि मे ब्रूहि यथा मे सुगतिर्भवेत् तेनैव मुक्ता साप्याः तं पृच्छन्तं पतिव्रता यानि कार्याणि वक्ष्यामि त्वया कर्माणि मे शृणु पोष्या माता त्वया तत्र निश्चयं भैक्षवृत्तिना अत्र वा तत्र वा ब्रह्मन् प्रायश्चित्तं च पक्षिणो यज्ञशर्मसुता कन्या भार्या तव भविष्यति तां गृहीष्वच्च धर्मेण गते त्वयि च दास्यसे पुत्रस्ते भविता तस्य मेकसन्ततिवर्धनः या वर्धनाद् वृद्धे पितृवत्ते भविष्यति पुनर्मृतायां भार्यायां भविता त्वं त्रिदण्डकः स यात्याश्रमधर्मेण यथोक्त्यानुष्ठितेन च नरसिंहप्रसादेन वैष्णवं पदमाप्स्यसे भाव्यमेतत्तु कथितं मया तव हि पृच्छतः मन्यसे नानृतं त्वेतत् कुरु सर्वं हि मे वचः ब्राह्मण उवाच गच्छामि मातृरक्षार्थं मद्देवाहं पतिव्रते करिष्ये तद्वचः सर्वं तत्र गत्वा सुवीक्षणे इत्युक्त्वा गतवान् ब्रह्मन् देवशर्मा ततस्त्वरन् संरक्ष मातरं यत्नात् क्रोधमोहविवर्जितः कृत्वा विवाहमुत्पाद्य पुत्रं वंशकरं शुभं मृतभार्यश्च सन्न्यस्य समलोष्टास्म कञ्चनः नरसिंहप्रसादेन परां सिद्धिम् अवाप्तवान् पवित्रता शक्तिरयं तवेरिता धर्मश्च मातुः परिरक्षणं परम् संसारवृक्षं न निहत्य बन्धनं छित्त्वा च विष्णोः पदमेति मानवः इति श्रीनरसिंहपुराणे ब्रह्मचारिसंवादो नाम त्रयोदशोऽध्यायः। अथ चतुर्दशोऽध्यायः। तीर्थ सेवन और आराधन से भगवान की प्रसन्नता, अनाश्रमी रहने से दोष तथा आश्रम धर्म के पालन से भगवत प्राप्ति का कथन। व्यास उवाच शृणुवत्स महाबुद्धे शिष्याश्चैतां परां कथां मयोच्यमानां शृण्वन्तो सर्वपापप्रणाशिनीं पुरा द्विजवर कश्चित् वेदशास्त्रविशारदः मृतभार्यो गतस्तीर्थं चक्रे स्नानं यथा विधिः तपसुतप्तं विजने निःस्पृहोदारकर्मणि भिक्षाहारप्रवसितो जपस्नानं परायणाः स्नात्वा स गंगां यमुनां सरस्वतीं पुण्यां वितस्तामथ गोमतीं च गयां समासाद्य पितॄन् पितामहान् सन्तर्पयन् सन् गतवान् महेन्द्रम् तत्रापि कुण्डेषु गिरौ महामते स्नात्वा तु दृष्ट्वा भृगुनन्दनोत्तमम् कृत्वा पितृभ्यस्तु तथैव तृप्तिं व्रजं वनं पापहरं प्रविष्टः धारां पतन्तीं महतीं शिलोच्चयात् सन्धार्य भक्त्या त्वनुनारसिंहे शिरस्य शेषागविनाशिनीं तदा विशुद्धदेहः स बभूव विप्रः विन्ध्याचले सक्तमनन्तमच्युतं भक्तिर्मुनीन्द्रैरपि पूजितं सदा आराध्य पुष्पैर्गिरिसम्भवे शुभे तत्रैव सिद्धिं त्वभिकाङ्क्ष्य संस्थितः स नारसिंहो बहुकालपूजया तुष्टः सुनिन्द्रागतमाह भक्तम् अनाश्रमित्वं गृहभङ्गकारणं यतो गृहाणाश्रममुत्तमं द्विज अनाश्रमे ते द्विजवेदपारगा न पेत्वहं नानुगृह्णामि चात्र
तथापि निष्ठां तव वीक्षसत्तम त्वयि प्रसन्नेन मयेत्युदीरितम् तेनैव मुक्ता परमेश्वरेण द्विजोऽपि बुद्ध्या प्रविचिन्त वाक्यम् हरे लङ्घ्यं नरसिंहं मूर्ते बाधं चिकृत्वा च यतिर्बभूव त्रिदण्डवृक्षा च पवित्रपाणे राप्लुत्यतो ये त्वगहारिणि स्थिता जपन्तदा मन्त्रमपास्तदोषम् सावित्रमेशं हृदये स्मरन् हरिं यथा कथञ्चित् प्रतिलभ्य शाकं भेक्षाभितुष्टो वनवासवासे अभ्यर्च विष्णुं नरसिंहमूर्तिं ध्यात्वा च नित्यं हृदि शुद्धमाद्यम् विविक्तदेशे विपुले कुशासने निवेश्य सर्वं हृदयेस्य सर्वं बाह्यं समस्तं गुणमिन्द्रियाणां विलेय भेदं भगवत्यनन्ते विज्ञेयमानन्दमजं विशालं सत्यात्मकं क्षेमपदं वरेण्यं सञ्चित्य तस्मिन् प्रविहाय देहं बभूव मुक्ता परमात्मरूपे इमां कथां मुक्तिपरां यथोक्तां पठन्ति ये नरसिंहस्मरन्तः प्रयागतीर्थप्लवने तु यत्फलं तत्प्राप्यते यान्ति हरे पदं महत् इत्येतदुक्तं तव पुत्र पृच्छता पुरातनं पुण्यतमं पवित्रकं संसारवृक्षस्य विनाशनं परं पुनः किमिच्छस्य विवाञ्छितं वद इति श्रीनरसिंहपुराणे चतुर्दशोऽध्यायः। अथ पंचदशोऽध्यायः संसार वृक्ष का वर्णन तथा इसे नष्ट करने वाले ज्ञान की महिमा। श्री शुक उवाच श्रोतुमिच्छाम्यहं तात साम्प्रतं मुनिभिः सह संसार वृक्षं सकलं येनेदं परिवर्तते वक्तुमर्हसि मे तात त्वयेतत् सोचितं पुरा नान्यो वेति महाभाग संसारोच्चारलक्षणम्। सूत उवाच सपुत्रेण वमुक्तस्तु शिष्याणां मध्यगेन च कृष्णद्वैपायनं प्राह संसारस्तरुलक्षणम्। व्यास उवाच शृण्वन्तो शिष्या सकला वत्स त्वं शृणु भावितः संसारवृक्षं वक्ष्यामि येन चेदं समावृतम् अव्यक्तमूलप्रभव तस्मादग्रे त्वथोत्थितः बुद्धिस्कन्दमयश्चैव इन्द्रियाकुङ्करोट्टरः महाभूतविशाखश्च विशेषे पत्रशाखवान् धर्माधर्मसुपुष्पश्च सुखदुःखफलोदयः आजीव्य सर्वभूतानां ब्रह्मवृक्षः सनातनः एतद् ब्रह्म परं चैव ब्रह्मवृक्षस्य तस्य तत् इत्येवं कथितं वत्स संसारवृक्षलक्षणम्। वृक्षमेनं समारूढ मोहमायन्ति देहिनः संसारन्ते सततं सुखदुःखसमन्विताः प्रायेण प्राकृतामर्त्या ब्रह्मज्ञानपरङ्मुखाः चित्त्वेनं तृतिनो यान्ते नो यान्ति ब्रह्मज्ञानिनः कर्मक्रिये महाप्राज्ञा नैनं छिन्दन्ति दुष्कृताः एनं छित्त्वा च भित्त्वा च ज्ञानेन परमासिना ततो मरत्वं ते यान्ते यस्मान्ना वर्तते पुनः देहदारमये पासे दृढं बद्धोऽपि मुच्यते ज्ञानमेव परं पुंसां श्रेयसामभिवाञ्छितम् तोषणं नरसिंहस्य ज्ञानहीन पशुः पुमान् आहार निद्रा भयमेथुनानि समानमेतत् पशुभिर्नराणां ज्ञानं नराणाम् अधिकं हि लोके ज्ञानेन हीना पशुभिः समानाः इति श्रीनृसिंहपुराणे पंचदशोऽध्यायः। अथ षोडशोऽध्यायः भगवान विष्णु के ध्यान से मोक्ष की प्राप्ति का प्रतिपादन। श्री शुक उवाच संसार वृक्षमारुह्य द्वन्द्वपाशशतैर्दृढै बध्यमान सुतैश्वर्ये पतितो योनिसागरे यः काम क्रोध लोभैस्तु विषये परिपीडितः बद्ध स्वकर्मभिर्गौणै पुत्रधारैषणादिभिः सकेन निस्तरत्याशु दुस्तरं भवसागरम्
पृच्छामाख्याहि मे तात तस्य मुक्तिः कथं भवेत्। श्रीव्यास उवाच शृणु वत्स महाप्राज्ञ यज्ञात्वा मुक्तिमाप्नुयात्। तच्च वक्ष्यामि ते दिव्यं नारदेन श्रुतं पुरा। नरके रौरवे घोरे धर्मज्ञानविवर्जिताः स्वकर्मभिर्महादुःखं प्राप्ता यत्र यमालये। महापापकृतं घोरं सम्प्राप्ता पापकृज्जनाः आलोक्य नारद शीघ्रं गत्वा यत्र त्रिलोचनः। गंगाधरं महादेवं शङ्करं शूलपाणिनं प्रणम्य विधिवद्देवं नारद परिपृच्छते। नारद उवाच यः संसारे महाद्वन्द्वे कामभोगे शुभाशुभे शब्दादिविषयैर्बद्ध पीड्यमानः षडूर्मिभिः कथं नु मुच्यते क्षिप्रं मृत्युसंसारसागरात्। भगवन् ब्रूहि मे तत्त्वं श्रोतुमिच्छामि शङ्कर। तस्य तद्वचनं श्रुत्वा नारदस्य त्रिलोचनः उवाच तं ऋषिं शम्भो प्रसन्नवदनो हरः। महेश्वर उवाच ज्ञानामृतं च गुह्यं च रहस्यं ऋषिसत्तमः। वक्ष्यामि शृणु दुःखघ्नं सर्वबन्धभयापहं। तृणादे चतुरास्यान्तं भूतग्रामं चतुर्विधं चराचरं जगत्सर्वं प्रसुप्तं यस्य मायया। तस्य विष्णुप्रसादेन यदि कश्चित् प्रबुध्यते स निस्तरति संसारं देवानामपि दुस्तरं। भोगेश्वर्यमदोन्मत्त तत्त्वज्ञानपराङ्मुखः संसारसु महापङ्के जीर्णा गौरिवमज्जते। यस्त्वामात्मन् निबध्नाते कर्मभिकोशकारवत् तस्य मुक्तिं न पश्यामि जनकोटिशतैरपि। तस्मान्नारद सर्वेशं देवानां देवमव्ययम् आराधयेत् सदा सम्यक् ध्यायेत् विष्णुं समाहितः। यस्तं विश्वमनाद्यन्तम् आद्यं स्वात्मनि संस्थितं सर्वज्ञममलं विष्णुं सदा ध्यायन् विमुच्यते। निर्विकल्पं निराकाशं निष्प्रपञ्चं निरामयं वासुदेवमजं विष्णुं सदा ध्यायन् विमुच्यते। निरञ्जनं परं शान्तम् अच्युतं भूतभावनं देवगर्गं विभुं विष्णुं सदा ध्यायन् विमुच्यते। सर्वपापविनिर्मुक्तमप्रमेयमलक्षणं निर्वाणमनघं विष्णुं सदा ध्यायन् विमुच्यते। अमृतं परमानन्दं सर्वपापविवर्जितं ब्रह्मण्यं शङ्करं विष्णुं सदा संकीर्त्य मुच्यते। योगेश्वरं पुराणाख्यम् अशरीरं गुहाशयम् अमात्रमयं विष्णुं सदा ध्यायन् विमुच्यते। शुभाशुभविनिर्मुक्ता मूर्मि षट्करपरं विभुम् अचिन्त्यममलं विष्णुं सदा ध्यायन् विमुच्यते। सर्वद्वन्द्वविनिर्मुक्तं सर्वदुःखविवर्जितम् अप्रतर्क्यमजं विष्णुं सदा ध्यायन् विमुच्यते। अनामगोत्रमद्वैतं चतुर्थं परमं पदं तं सर्वहृद्गतं विष्णुं सदा ध्यायन् विमुच्यते। अरूपं सत्यसङ्कल्पं शुद्धमाकाशवत्परम् एकाग्रमनसां विष्णुं सदा ध्यायन् विमुच्यते। सर्वात्मकं स्वभावस्थं आत्मचैतन्यरूपकं शुभ्रमेकाक्षरं विष्णुं सदा ध्यायन् विमुच्यते। अनिर्वाच्यमभिज्ञेयम् अक्षरादिमसम्भवम् एकं नूत्नं सदा विष्णुं सदा ध्यायन् विमुच्यते। विश्वाद्यं विश्वगोप्तारं विश्वादं सर्वकामदं स्थानत्रयात्मिकं विष्णुं सदा ध्यायन् विमुच्यते।
सर्वदुःखक्षयकरं सर्वशान्तिकरं हरिं सर्वपापहरं विष्णुं सदा ध्यायन् विमुच्यते। ब्रह्मादिदेव गन्धर्वै मुनिभिः सिद्धचारणै योगिभिः सेवितं विष्णुं सदा ध्यायन् विमुच्यते। विष्णो प्रतिष्ठितं विश्वं विष्णुर्विश्वे प्रतिष्ठितः विश्वेश्वरमजं विष्णुं कीर्तयन्नैव मुच्यते। संसारबन्धनान्मुक्तिम् इच्छन् काममशेषतः भक्त्यैव वरदं विष्णुं सदा ध्यायन् विमुच्यते। व्यास उवाच नारदेन पुरा पृष्ट एवं स वृषभध्वजः यदुवाच तदा तस्मै तन्मया कथितं तव तमेव सततं ध्याहि निर्बीजं ब्रह्म केवलम् अवाप्स्यसि ध्रुवं तात शाश्वतं पदमव्ययम्। श्रुत्वा सुरर्षिर्षि विष्णु प्राधान्यमिदमीश्वरात् स विष्णुं सम्यगाराध्य परां सिद्धिम् अवाप्तवान्। यश्चैनं पठते चैव नृसिंहकृतमानसः शतजन्म कृतं पापम् अपि तस्य प्रणश्यते। विष्णोस्तवमिदं पुण्यं महादेवेन कीर्तितम् प्रातः स्नात्वा पठे नित्यम् अमृतत्वं स गच्छति। ध्यायन्ति ये नित्यमनन्तमच्युतं हृत्पद्ममध्येष्वथ कीर्तयन्ति ये उपासकानां प्रभुमीश्वरं परं ते यान्ति सिद्धिं परमां तु वैष्णवीम्। इति श्रीनरसिंहपुराणे विष्णुस्तवराजनिरूपणे षोडशोऽध्यायः। अथ सप्तदशोऽध्यायः अष्टाक्षर मंत्र और उसका माहात्म्य। श्री शुक उवाच किं जपन्मुच्यते तात सततं विष्णु तत्परः संसार दुःखात् सर्वेषां हिताय वद मे पितः। व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमम् यं जपन्मुच्यते मर्त्यो जन्म संसार बन्धनात्। हृत्पुण्डरेकमध्यस्थं शङ्खचक्र गदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्यात् जपं द्विजः। एकान्ते निर्जनस्थाने विष्णवग्रे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै। अष्टाक्षरमन्तस्य ऋषिर्नारायणः स्वयं छन्दश्च दैवी गायत्री परमात्मा च देवता। शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मोकारं वर्णतः कृष्णं नाकारं रक्तमुच्यते। राकारं रङ्कुमाभं तु यकारं पेतमुच्यते णाकारमञ्जनाभं तु यकारं बहुवर्णकम्। ॐ नमो नारायणायेति मन्त्र सर्वार्थसाधकः भक्तानां जपतां तात स्वर्गमोक्षफलप्रदः। वेदानां प्रणवेनैष सिद्धो मन्त्रः सनातनः सर्वपापहर श्रीमान् सर्वमन्त्रेषु चोत्तमः। एनमष्टाक्षरं मन्त्रं जपन्नारायणं स्मरेत् सन्ध्यावसाने सततं सर्वपापै प्रमुच्यते। एष एव परो मन्त्र एष एव परं तपः एष एव परो मोक्ष एष स्वर्ग उदाहृतः। सर्ववेदरहस्तेभ्यः सार एष समुद्धृतः। विष्णुनां वैष्णवानां हि हिताय मनुजां पुरा एवं ज्ञात्वा ततो विप्रो यष्टाक्षरमिमं स्मरेत्। स्नात्वा शुचे शुचौ देशे जपेत् पापविशुद्धये जपे दाने च होमे च गमने ध्यानपर्वसु जपे नारायणं मन्त्रं कर्म पूर्वे परे तथा जपे सहस्रं नियुतं शुचिर्भूत्वा समाहितः। मासे मासित द्वादश्यां
विष्णुर्भक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेद्यस्तु नमो नारायणं शतं स गच्छेत् परमं देवं नारायणमनामयम् गन्धपुष्पादिभिर्विष्णुम् अनेनाराध्य यो जपेत् महापातकयुक्तोऽपि मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिं प्रथमेन तु लक्ष्येण आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्ष्येण मुनिसिद्धिमवाप्नुयात् तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात् चतुर्थेन तु लक्ष्येण हरे सामीप्यमाप्नुयात् पञ्चमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात् तथा षष्ठेन लक्ष्येण भवेद् विष्णुस्थिरा मतिः सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छते स्वस्वधर्मसमायुक्तो जपं कुर्याद्विजोत्तमः एतत् सिद्धिकरं मन्त्रम् अष्टाक्षरतमन्त्रितः दुःस्वप्नासुरपैशाच उरगा ब्रह्मराक्षसाः जापिनं नोपसर्पन्ते चौरक्षुद्राधयस्तथा एकाग्रमनसा व्याघ्रो विष्णुभक्तो दृढव्रतः जपे नारायणं मन्त्रम् एतन्मृत्युभयापहम् मन्त्राणां परमो मन्त्रो देवतानां च देवताम् गुह्यानां परमं गुह्यम् ओमकारान्त्यराष्टकम् आयुष्यं धनपुत्रांश्च पशून् विद्यान् महद्यशः धर्मार्थकाममोक्षांश्च लभते च जपन्नरः एतत् सत्यं च धर्म्यं च वेदश्रुतिनिदर्शनात् एतत् सिद्धिकरं नृणां मन्त्ररूपं न संशयः ऋषयः पितरो देवाः सिद्धास्त्वसुरराक्षसाः एतदेव परं जप्त्वा परं सिद्धिमितो गताः ज्ञात्वा यस्त्वात्मनः कालं शास्त्रान्तरविधानतः अन्तकाले जपन्नेते तद्विष्णु परमं पदं नारायणाय नम इत्यमेव सत्यम् संसारघोरविषसंहरणाय मन्त्रः शृण्वन्तु भव्यमतयो मुदितास्त्वरागा उच्चैस्तरामुपदिशाम्यहमूर्ध्वबाहुः भूत्वोर्ध्वबाहुरद्याद्यं सत्यपूर्वं ब्रवीम्यहम् हे पुत्र शिष्या शृणुत न मन्त्रोष्टाक्षरात् परः सत्यं सत्यं पुनः सत्यं मुक्षिप्य भुजमुच्यते वेदाक्षास्त्रं परं नास्ति न देव केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इत्येतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदं कथाश्च विविधा प्रोक्ता मया भज जनार्दनम् अष्टाक्षरमिमं मन्त्रं सर्वदुःखविनाशनं जपपुत्र महाबुद्धे यदि सिद्धिमभीप्ससे इदं स्तवं व्यासमुखात् तु निःसृतं सन्धात्रये ये पुरुषा पठन्ते ते धौतपाण्डुर्रपटा इव राजहंसा संसारसागरमपेतभयास्तरन्ते इति श्रीनरसिंहपुराणे अष्टाक्षरमाहात्म्यं नाम सप्तदशोऽध्यायः। अथ अष्टादशोऽध्यायः प्रारभ्यते। भगवान सूर्य द्वारा संज्ञा के गर्भ से मनु, यम और यमी की छाया के गर्भ से मनु, शनैश्चर एवं तपति की उत्पत्ति तथा अश्वारूप धारिणी संज्ञा से अश्विनी कुमारों का प्रादुर्भाव। सूत उवाच इति श्रुत्वा कथा पुण्या सर्वपाप प्रनाशिनी नानाविधा मुनिश्रेष्ठा कृष्णद्वैपायनात् पुनः शुकः पूर्वं महाभागो भरद्वाजो महामते सिद्धैरन्यश्च सहितो नारायण परो भवत्
एवं ते कथिता विप्र मार्कण्डेयादिका कथाः मया विचित्रा पापज्ञः किं भूयः श्रोतुमिच्छसि। भरद्वाज उवाच वस्वादीनां तथा प्रोक्ता मम सृष्टिस्त्वया पुरा अस्मिन्नोर्मरुतां चैव नोक्तोत्पत्तिस्तु तां वद। सूत उवाच मरुतां विस्तरेणोक्ता वैष्णवाख्ये महामते पुराणे शक्तिपुत्रेण पुरोत्पत्तिश्च वायुना अस्मिन्नोर्देवयोश्चैव सृष्टिकर्ता सुविस्तरात्। संक्षेपात् तव वक्ष्यामि सृष्टिमेतां शृणुष्व मे। दक्षकन्यादितिः अदितेरादित्यः पुत्रः तस्मै त्वष्टा दुहितरं संज्ञां नामकन्यां दत्तवान्। सोऽपि त्वां श्रीं रूपवतीं मनोज्ञां प्राप्य तया सहरे मे। सा कतिपयात् कालात् स्वभर्तुरादित्यस्य तापमसहन्तीं पितुर्गृहं जगाम। तामवलोक्य सुतां पितोवाच किं पुत्रि तव भर्ता सविता स्नेहात् त्वां रक्षत्युत पुरुष इति। एवं पितुर्वचनं श्रुत्वा संज्ञातं प्रत्युवाच दग्धाहं भर्तुः प्रचण्डतापादिते। एवं श्रुत्वा तामः पिता गच्छ पुत्रे भर्तुर्गृहमिति। युवति स्त्रीणां भर्तुः शुश्रूषणमेव धर्मः श्रेयान्। अहमपि कतिपय दिवसादागत्यादित्यस्योष्णतां जामातुरुद्धरिष्यामि। इत्युक्त्वा सा च पुनर्भर्तुगृहं प्राप्य कतिपय दिवसान् मनुं यमिं यमं चापत्यत्रयमादित्यात् प्रासूत। पुनस्तदुष्णतामसहन्तीं छायां भर्तुरुपभोगाय स्वप्रज्ञाबलेनोपाद्य तत्र संस्थाप्य गत्वोत्तरकुरु नदीस्थायाश्वे भूत्वा विचचार। आदित्योऽपि संज्ञेयमिति मत्वा तस्यां जायां पुनरपत्यत्र यमुत्पादयामास। मनुं शनैश्चरं तपतिं च स्वेष्वपत्येषु पक्षपातेन वर्तन्तीं छायां दृष्ट्वा यमः स्वपितरमाह नेयमस्मन्मातेते। पितापि तच्छ्रुत्वा भार्यां प्राह सर्वेष्वपत्येषु सममेव वर्ततामिति। पुनरपि स्वेष्वपत्येषु स्नेहात् प्रवर्तन्तीं छायां दृष्ट्वा यमो यमीचतां बहुविधमपि थम्बुवाच। आदित्यसन्निधानात् तूष्णीं बभूवतुः ततश्छाया तयो शापं दत्तवते। यमत्वं प्रेतराजो भव यमित्वं यमुना नाम नदी भवेते। ततः क्रोधादादित्योऽपि छायापुत्रयोः शापं दत्तवान्। हे पुत्र शनैश्चरत्वं ग्रहो भव क्रूरदृष्टिर्मन्दगामी च पापग्रहस्त्वं च पुत्रितपते नाम नदी भवेते। अथादित्यो ध्यानमास्थाय संज्ञा क्व स्थितेति विचारयामास। स दृष्ट्वानुत्तरकुरुषो ध्यानचक्षुषा स्वे भूय विचरन्तीं स्वयं च स्वरूपेण तत्र गत्वा तया सह सम्पर्कं कृतवान्। तस्यामेवादित्यादश्विनावुत्पुत्रौ तयोरतिशयवपुरुषो साक्षात् प्रजापतिरागत्य देवत्वं यज्ञभागत्वं मुख्यं च देवानां भिषजत्वं दत्त्वा जगाम। आदित्यश्चाश्वरूपं विहाय स्वभार्यां संज्ञां त्वाष्ट्रीं स्वरूपधारिणीं नीत्वा स्वरूपमास्थाय दिवं जगाम। विश्वकर्मा चागत्य आदित्यं नामभिस्तुत्वा तदतिशयोष्णतांशतामसासयामास। एवं वा कथिता विप्रा अश्विनोत्पत्तिरुत्तमा पुण्या पवित्रा पापग्ने भरद्वाज महामते। आदित्यपुत्रो भिषजोऽसुराणां
दिव्येन रूपेण विराजमानौ श्रुत्वा तयोर्जन्म नरः पृथिव्यां भवेत् स्वरूपो दिवि मोदते च इति श्रीनरसिंहपुराणे अश्विनोर्पत्तिर्नाम अष्टादशोऽध्यायः। अथ एकोनविंशतितमोऽध्यायः। विश्वकर्मा द्वारा 108 नामों से भगवान सूर्य का स्तवन। भरद्वाज उवाच यस्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यस्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते। आदित्य सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथन शम्भो त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः कपिल तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाले च तमोघ्न तेजसां निधिः आतपे मण्डले मृत्युः कपिल सर्वतापनः हरिर्विश्वो महातेजा सर्वरत्नप्रभाकरः अंशुमाले तिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपते श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशे सहस्रांशो प्रतर्दनः धर्मरश्मि पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेय गते शूर तेजो राशिर्महायशाः भ्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुप्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदप्रभुः धनदा प्राणदः श्रेष्ठः कामदः कामरोपधृक् तरणे शाश्वतः शास्ता शास्त्रज्ञस्तपनशयः वेदगर्भो विभुर्वीरः शान्तः सावित्रिवल्लभः ध्येयो विश्वेश्वरो भर्ता लोकनाथो महेश्वरः महेन्द्रो वर्णो धाता विष्णुरग्निर्दिवाकरः एतैस्तो नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवन् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातया त्वदुद्दिष्टं मया ज्ञातम् एवमोष्णं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विजा शान्तोष्ण सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्च भवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मास्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वं वरदोऽहं तवानघ इत्युक्तो भानुना सोऽथ विश्वकर्मा ब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तुष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्कर तेनैव मुक्तो दिनकृत्तथेति त्वष्टारमुक्त्वा विरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्यः इति श्रीनरसिंहपुराणे 19विंशोऽध्यायः। अथ 20तमोऽध्यायः। मारुतों की उत्पत्ति। सूत उवाच
साम्प्रतं मारुतोत्पत्तिं वक्ष्यामि द्विजसत्तमा। पुरा देवासुरै युद्धे दैवैरिन्द्रादिभिर्दितैः पुत्रा पराभूतादितिश्च विनष्टपुत्रा महेन्द्रदर्पहरं पुत्रमिच्छन्ते कश्यपमर्षिं स्वपतिम् आराधयामास। सा च तपसा सन्तुष्टो गर्भधानं चकार तस्यां पुनस्तामेव मुक्तवान् यदि त्वं शुचिः सते सरच्छतमिमं गर्भं धारयिष्यसि। ततश्च महेन्द्रदर्पहन्ता पुत्रो भविष्यति इत्येव मुक्ता सा च तं गर्भं धारयामास। इन्द्रोऽपि तज्ज्ञात्वा वृद्धब्राह्मणरूपेण गत्या दिदि पार्श्वं स्थितवान्। किञ्चिदुन्नपूर्णे वर्षशते पादशौचम् अकृत्वा दितिशयनमारुह्य निद्रां गतः। सोऽपि लब्धावसरो वज्रपाणिस्तत्कुक्षिं प्रविश्य वज्रेण तं गर्भं सप्तजा चिच्छेद। सोऽपि तेन प्रच्छिद्यमानो रुरोद। मारोदीरिति वदन् इन्द्रस्तान् सप्तधैकैकं चिच्छेद। सप्तधा ते सर्वे मरुतो यतो जातमात्रान् मां रोदीरित्युक्तवान्। महेन्द्रस्य सहाया अमी मरुतो नाम देवा बभूवुः। एवं मुने सृष्टिरियं तवेरिता देवासुराणां नरनागरक्षसां वियन्मुखानामपि य पठेदिदं शृण्वश्च भक्त्या हरिलोकमेति सः। इति श्रीनरसिंहपुराणे 20तमोऽध्यायः। अथ 21ोऽध्यायः। सूर्यवंश का वर्णन। भरद्वाज उवाच अनुसर्गश्च सर्गश्च त्वया चित्रा कथेरिता वंशमन्वन्तरे ब्रूहि वंशानुच्चरितं च मे। सूत उवाच राज्ञां वंशपुराणेषु विस्तरेण प्रकीर्तितः संक्षेपात् कथयिष्यामि वंशमन्वन्तराणि ते। वंशानुचरितं चैव शृणु विप्र महामते। शृण्वन्तो मुनयश्चैमे श्रोतुमागत्य ये स्थिताः। आदौ तावद् ब्रह्मा ब्रह्मणो मरीचिः मरीचेः कश्यपः कश्यपादादित्यः आदित्यान्मनुः मनोरिक्ष्वाकुः इक्ष्वाकुर्विपक्षिः विकुक्षिर्द्योता द्योताद्वेनो वेनात् पृथुः पृथो पृथाश्वः पृथाश्वादसङ्ख्याताश्वः असङ्ख्याताश्वान् धाता मान् धातु पुरुत्कुत्सः पुरुकुत्सात् द्विषदो दृषदादभिशम्भुः अभिशम्भुर्दारुणो दारुणात् सगरः सगराध्यश्व हर्यश्वाद्दारीतः हारीताद्रोहिताश्व रोहिताश्वादंशुमान् अंशुमतो भगीरथः भगीरथात् सौदासः सौदासाश्शत्रुन्दमः शत्रुन्दमादनरण्यः अनरण्यद्दीर्घबाहुः दीर्घबाहुरजः अजा दशरथः दशरथाद्रामः रामाल्लवः लवात् पद्मः पद्मादनुपर्णः अनुपर्णाद् वस्त्रपाणिः वस्त्रपाणे शुद्धोदनः शुद्धोदनाद् बुधः बुधादादित्यवंशो निवर्तते।